तस्यात्मजास्तुयुदमीश पुनः सहस्रम् श्रीनारदस्य वजसा तव मार्गमाभुः नैकत्र वास मृषये स मेने षष्ट्या तदो दुहिदृभिः स्रजद कुलौघान् दौहित्र सूनुरद तस्य सविश्वभः त्वस्तोत्र वर्मिद मजापयदिन्द्रमाजौ देव त्वदीय महिमा खलु सर्वजैत्रः प्राक्षूरसेन विषये किल चित्रकेदुः पुत्राग्रही नृपदिरङ्गिरसप्रभावात् लब्धैकपुत्रमदतत्र हदे सपत्नी सङ्गैरमुह्यदवशस्तवमाययासौ तं नारदस्तु सममङ्गिरसा दयालुः सम्प्राप्य तावदुपदर्श्यसुदस्य जीवम् कस्यास्मि पुत्र इति तस्य गिराविमोहं त्यक्त्वा त्वदर्चनविधौ नृपदं न्ययुङ्क्ता स्तोत्रं च मन्त्रमभिनारदतोलब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतिदां स हि सप्तरात्रे लब्ध्वाप्यकुण्डमदिरन्वजद्भवन्तम् तस्मै मृणालधवलेन सहस्रशीर्ष्णारूपेण बद्धनुदि सिद्धगणा वृदेन प्रादुर्भवन्न चिरदोऽनुदिभिप्रसन्नः दत्त्वात्मतत्त्वमनुगृह्यतिरो ददाद ൌലിര ദ ലക്ഷ ലക്ഷം വർഷാണി ർഷമേഷു കാ സങ്കാപയ ഗുണഗണി തവ സുന്ദരീ സിഗരഹിതോ ചാര അത്യന്തലയാണുനൂനം സര ഉപയ്യമാപ്യമഹ സമാജ നിശങ്കമംഗത വല്ലഭമംഗജാരീ തങ്കരം പരിഹസന്ഷ निःसंभ्रमस्त्वयचिदशापमोक्षः कृ सुरत्वमुपगम्य सुरेन्द्रयोदी भक्त्यात्मतत्त्वकथनैः समरे विजित्रम् चत्रोरभिभ्रममभास्य गदपदं दे त्वल्सेवनेन दिदिरिन्द्र वदो तान् प्रत्युदेन्द्र सुहृदो मरुदोभिलेभे दुष्टाशयेऽभि शुभदैव भवन्निषे तत्तादृशस्त्वमव माम् पवनालयेश श्रीहरि नमा गोपिगा जीवनस्मरणम् गोविन्दा गोविन्दा.